नवग्रहपीडाहरस्तोत्रम् ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी ससुधामूर्तिस्सुधाघात्रस्सुरालनः विषमस्थानसम्भूतं पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष सदा लोकहिते रतः अनेकशिष्यसम्पूर्णं पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिराम महाव्रक्तो दीर्घदंशो महाबलः अदनुच्छर्त्यकेशश्च पीडां हरतु मे सिकिः अनेकरूपवर्ते च शतस्नो दशसहस्रशः उत्पातरुजो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी ससुधामूर्तिस्सुधागात्रस्सुरालनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृदृष्टिहर्तां च पीडां हरतु मे कुजः उत्पादरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष सदा लोकहिते रतः अनेकशिष्यसम्पूर्णं पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिराम महाभक्तो दीर्घदंष्टो महाबलः अदनुषोर्ध्वकेशश्च पीडां हरतु मे सिकिः अनेकरूपवर्चश्च शतकृष्णो दशसहस्रशः उत्पातरुजो जगतां पीडां हरतु मे दमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी ससुधामूर्तिस्सुधागात्रस्सुरालनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेज जगतां भयकृतः सदा वृष्टिगुरुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्रीं विशालाक्ष सदा लोके हिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेवो विशालाक्ष शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिराम महाभक्तो दीर्घदंष्टो महाबलः आदनुषोर्ध्वकेशश्च पीडां हरतु मे सिकिः अनेकरूपवर्त्ये च शतसो दशसहस्रशः उत्पातरुजो जगत्